कर्पूरं च प्रदीपितम् आराधिक्यम् अहं कुर्मे पश्य मे वरदो भव श्रीगणेशाम्बिकाभ्यां नमः आराधिक्यं समर्पयामि पुष्पम् आदाय पुष्पाञ्जलिं माहुं यज्ञेन यज्ञमयजन्त देवासानि धर्माणि प्रथमान्यासन्नः देहानाकं महिमानः सजन्तत्र पूर्वे साध्याः सन्ति देवाः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाणात् परमेश्वर श्रीगणेशाम्बिकाभ्यां नमः मन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणा ॐ यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणाया पदे पदे ॐ जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः ते खागुं सहस्रयोजने बधन्वानि तन्मसि श्रीगणेशाम्बिकाभ्यां नमः गणेशाम्बिका परितः प्रदक्षिणां करोमि विशेषार्घ्यः ॐ रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानामभयं कर्ता त्राता वैभवार्णवात् गन्धे मातुर्कृपा सिन्धो तानि मातुर्भुजप्रभो वरदस्त्वं वरं देहि वाञ्छितं वाञ्छितार्थदा अनेन सफलार्घ्येण पूजा सफलो अस्तु सदा मम यजमानस्य गणेशाम्बिकाभ्यां नमः विशेषार्घ्यं समर्पयामि पुनः हस्ते पुष्पाणि आदाय गणेशाम्बिकाभ्यां प्रार्थना ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः नमस्ते रुद्ररूपाय करिरूपाय ते नमः विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायक लम्बोदर नमस्तुभ्यं सततं मोदकप्रिय निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ श्रीगणेशाम्बिकाभ्यां नमः प्रार्थनापूर्वकं नमस्कारं समर्पयामि अनेन कृतेन षोडशोपचाराख्येन पूजनेन श्रीगणेशाम्बिका प्रियतां नमः।